स्नादाय भगवान् सूर्यनारायणः गन्धार्पणेन प्रीयन्ताम्। पुनश्च पुष्पं गृहीत्वा आवाहयेत्वा द्विभुजो दिनेशो शबदास्य बाहुन् द्विमणिग्रहेशं सिन्दूरवर्ण प्रतिमाभासं भजामि सूर्यं कुलवृद्धिहेतुं, भजामि सूर्यं कुलवृद्धिहेतुं, भजामि सूर्यं कुलवृद्धिहेतुम्। ॐ ह्रीं ॐ श्री नमो नमः। पुष्पार्थर्चन पुष्पं समर्पयामि, नमो नमः। पुष्पपात्रम् अवलोकय, सुमाल्यानि सुगन्धिन्ये मालत्यादि प्रभो मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। ॐ ह्रीं ॐ शगुणिसूर्यादित्याय सायधाय सङ्गभङ्गाय मार्तण्डवल्लभाय नमो नमः। शिरसि पुष्पाणि पौषट्, पुष्पमुद्रां प्रदर्शय, जलधारं दद्यात्, मुखवासं प्रदर्शय, गन्धेन उष्मादाय भगवान् सूर्यनारायणाय पुष्पार्पणेन प्रीयन्ताम्। अतः परं पुष्पधूपद्वयर्मध्ये तथा आभरण पूजयेत्। ॐ ह्रां हृदयाय नमः। ॐ ह्रीं शिरसि।